अथ चतुर्थो अध्यायः। महर्षि व्यास का असंतोष। व्यास उवाच इति ब्रवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धकुलपते सूतं बहुवृच शौनको ब्रवीत्। शौनक उवाच सूत सूत महाभाग वदनो वदतां वर कथां भागवतीं पुण्यां यथाह भगवान् शुकः। कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना कुतः सञ्चोदितः कृष्णः कृतवान् संहिता मुनिः। तस्य पुत्रो महायोगे समदृङ्निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढ इवेयते। दृष्ट्वा नुयान्ति ऋषिमात्मजमप्यनग्नम् देव्यो ह्रिया परिदधुर्न सुतस्य चित्रम्। तद्वीक्ष्य पृच्छति मुनो जगदुस्तवास्ति स्त्रीपुंविदा न तु सुतस्य विविक्तदृष्टेः। कथमालक्षितः पौरे सम्प्राप्तः कुरु जङ्गलान् उन्मत्तमूकजडवत् विचरन् गजसाह्वये। कथं वा पाण्डवेयस्य राजर्षेर्मुनिना सह संवाद समभूत्तात् यत्रैषा सात्वते श्रुतिः। सगोदोहन मात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागस्तीर्थे कुर्वस्तदाश्रमम्। अभिमन्युसुतं सूता प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यम् कर्माणि च गृणीहिनः। स सम्राट् कस्य वा हेतोः पाण्डूनां मानवर्धनः। प्रायोपविष्टो गङ्गायाम् अनादृत्याधिराट्श्रियम् नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः। कथं सवेराश्रियमङ्गदुस्त्यजाम् युवेशतोस्त्रष्टुमहो सहासुभिः। शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयम् मुमोच निर्विद्य कुतः कलेबरम्। तत्सर्वं न समाचक्ष्व पृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र छान्दसात्। सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगे वासव्यां कलया हरेः। स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचे विवेक्तदेश आसेना उदते रविमण्डले। परावरज्ञ स ऋषिः कालेनाव्यक्तरंहसा युगधर्मव्यतिकरम् प्राप्तम् भुवि युगे युगे। भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम्। अश्रद्धधानान्निसत्त्वान् दुर्मेधान् ह्रसितायुषः। दुर्भगाश्च जनान् वेक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यत् दद्यो हितममोघगृक्। चातुर्होत्रं कर्म शुद्धम् प्रजानां वीक्ष्य वैदिकम् व्यदधाद्यज्ञसन्तत्यै वेदमेकं चतुर्विधम्। ऋग्यजुसामथार्वाख्यां वेदाश्चत्वार उद्धृताः। इतिहासपुराणं च पञ्चमो वेद उच्यते। तत्र वेदधर पैलः सामगो जैमिनिः कविः। वैशम्पायन एवैको निष्णातो यजुषामुत। अथर्वाङ्गिरसामासीत् सुमन्तुर्दारणो मुनिः। इतिहासपुराणानां पितामेरो महर्षणः। त एतर्षयो वेदम् स्वं स्वं व्यस्यन्ननेकधा। शिष्ये प्रशिष्येस्तच्छिष्ये वेदास्ते शाखिनो भवन्। त एव वेदा दुर्मेधे धार्यन्ते पुरुषैर्यथा। एवं चत्वार भगवान् व्यास कृपणवत्सलः। त्रिशूद्रद्विजबन्धूनां त्रही न श्रुतिगोचरा। कर्म श्रेयसि मूढानां श्रेय एवं भवेदिह। इति भारतमाख्यानम् कृपया मुनिना कृतम्। एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः। सर्वात्मकेनापि यदा न तुष्यद्धृदयं ततः नाते प्रसिद्धृतजयः सरस्वत्यास्तटे शुचौ। वितर्कयन् विविक्तस्था इदं प्रोवाच धर्मवित्। धृतव्रतेन हि मया छन्दांसि गुरवोऽग्नयः
मान्यता निर्व्यलेकेन गृहीतं चानुशासनम् भारतव्यपदेशेन याम्नायार्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि बत मे दह्यो ह्यात्मा चैवात्मना विभुः असम्पन्न इवा भाते ब्रह्मवर्चस्य सत्तमः किम वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां त एव यच्युतप्रियाः तस्यैवमखिलमात्मानं मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागात् आश्रमं प्रागुदाहृतं तमभिज्ञाय सहसा प्रत्युत्थाय गतं मुनिः पूजयामास विधिवन् नारदं सुरपूजितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः। भगवान के यश कीर्तन की महिमा और देवर्षि नारद जी का पूर्व चरित्र। सोत उवाच अथ तं सुखमासेन उपासेनं बृहच्छ्रवाः देवर्षि प्राह विप्रर्षिं वीणापाणिस्मयन्निव। नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा जिज्ञासितं सुसम्पन्नम् अपि ते महद्भुतम् कृतवान् भारतं यस्त्वं सर्वार्थ परिबृंहितं जिज्ञासितमधेतं च यत्तद् ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थ इव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तम् तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तमगाधबोधम् पृच्छामहे त्वात्मभवात्मभूतम् स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेशो मनसैव विश्वम् सृजत्यवत्यत्तिगुणैरसङ्गः त्वम् पर्यटन्नर्क इव त्रिलोके मन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनमलं विचक्ष्व। श्रीनारद उवाच भवतानुदितप्रायम् यशो भगवतो मलम् येनैवासो न तुष्येत मन्ये तद्दर्शनमखिलम् यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा यन्वर्णितः न यद्वचश्चत्र पदं हरिर्यशो जगत्पवित्रं प्रगृणीत कर्हिचित् तद्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षया तद्वा विसर्गो जनतागविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि शृण्वन्ति गायन्ति गृह्णन्ति साधव नैष्कर्म्यमप्यच्युत भाववर्जितम् न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनः शश्वत बभ्रमेश्वरे न चार्पितं कर्म यदप्यकारणम् अथो महाभाग भवान् मोघदृक् शुचिश्रवा सत्यरतो धृतव्रतः उरुक्रमस्याखिल बन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितम् ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि च दुःखिता मते लभेद्वाताहतनौरिवास्पदम् जुगुप्सितं धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतेतरस्थितो न मन्यते तस्य निवारणं जनः विचक्षणोऽस्यार्हति वेदितुं विभो रनन्तपारस्य निवृत्तितः सुखम् प्रवर्तमानस्य गुणैरनात्मना ततो भवान् दर्शय चेष्टितं विभोः त्यक्त्वा स्वधर्मं चरणाम्बुजं हरे भजन्न पक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रमबुद्धमुष्य किम् को वार्थ आप्तो भजतां स्वधर्मतः तस्यैव हेतो प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपद्यथ तल्लभ्यते दुःखवदन्यत सुखम् क
कालेन सर्वत्र गभीररंहसा न वै जनो जातु कथञ्चनाव्रजे मुकुन्दसेव्यन्यवदङ्ग संस्कृतिम्